अस्तु मान्यः मङ्गलाचरणं कुर्मः। नमस्कारः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः पाणिनिकात्य श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायगुरुभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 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 षट्त्रिंशः पाठः खलु? न न अष्टात्रिंशः पाठः प्रवृत्तः। अस्मिन् अष्टात्रिंशे पाठे तावत् हा तत्र नासिकास्तनयोर्ध्माधेटोः इति सूत्रं पठितम्। नासिका इति उपपदे स्तन इति उपपदे च ध्मा धातोः धेट धातोः च खष् प्रत्ययः भवति इत्यस्य अर्थः दृष्टः। यथासङ्ख्यनियमः अत्र न प्रवर्तते इति एतदर्थम् अत्र वार्तिकं किञ्चन पठितं स्तनधेटोः नासिकायां ध्मश्चेति वाच्यम् इति। स्तनन्धयति इति स्तनन्धयः धेटष्टित्वात् स्तनन्धयी नासिकान्धमः नासिकन्धमः नासिकन्धयः धेट धातोः नासिकन्धयः इति रूपमपि साधितम्। आम् एतावान् एव विषयः पठितः खलु अस्माभिः। इतः इदानीं नवत्रिंशस्य पाठस्य आरम्भः अस्माकं क्रमे भवति। ततः तत्र अग्रिमं सूत्रं पठनीयमस्ति। पठितं विषयमादाय कोऽपि प्रश्नः कापि जिज्ञासा यदि भवति भवन्तः प्रष्टुमर्हन्ति अथवा पाठान्ते अपि प्रष्टुं शक्यते। अस्तु तत्र सूत्रमस्ति अग्रे। वयं खशः प्रकरणे स्मः। खश् इति प्रत्ययः कृत् यः कर्तृर्थे विधीयते तत् तं प्रत्ययं वयं पठन्तः स्मः। कानिचन सूत्राणि अत्र खश विधायकानि पठितानि सन्ति। तेषु खश विधायकेषु सूत्रेषु एव अग्रिमं सूत्रम् इदानीं पठ्यते। मम शब्दः सम्यक् श्रूयते खलु मान्यः? आं महोदय, श्रूयते। समीचीनम्। सूत्रमस्ति अग्रे नाडीमुष्ट्योश्च इति। तत्र नाडीमुष्ट्योः सप्तमी विभक्तेः द्विवचनान्तं पदं भवति। नाडीमुष्ट्योः नाडी च मुष्टिश्च नाडीमुष्टी इतरेतरयोगद्वन्द्वः तयोः नाडीमुष्ट्योः च इति अव्ययपदं भवति। नासिकास्तनयोर्ध्माधेटोः इति सूत्रात् ध्माधेटोः इति पदस्य अनुवृत्तनम् अत्र भवति। धातोः प्रत्ययः परश्च एते अधिकाराः अत्र सम्बद्धाः भवन्ति। एजेः खश् इत्यतः खश् इत्यनुवर्तते। सुपि स्थ इत्यतः सुपि अनुवर्तते। कर्मण्यण् इत्यतः कर्मणि इति च अनुवर्तते। अतः अनुवृत्त्यादिकं सर्वं मनसि कृत्य सूत्रार्थम् अधुना पश्यामः। आम् एकः विषयः अत्रापि अवधेयः यत् तत्र नाडीमुष्ट्योः इति यदस्ति सप्तम्यन्तं पदं तत्र सप्तमी परनिमित्तसप्तमी न अपि तु उपपद संज्ञा विधायिका एषा सप्तमी भवति। अतः अत्र सूत्रार्थः अवलोक्यताम्। एतयोः उपपदयोः नाम नाडी इति उपपदं यदा भवति अथवा मुष्टि
मुष्टि इति च यदा उपपदं भवति, अपि च कर्मणोः इत्युक्तं, नाम नाडी इति शब्दः कर्मत्वेन उपपदं स्यात्, अर्थात् नाडीम् इति द्वितीयविभक्तेः एकवचनान्ततया उपपदं स्यात्। मुष्टिम् इत्यपि द्वितीया एकवचनान्तत्वेन उपपदं स्यात्। तदा धमाधातोः धेट् धातोः च खश् इति प्रत्ययः भवति। यथा गते सूत्रे यथासङ्ख्यनियमस्य बाधनाय वार्तिकं पठितं तद्वद् अत्रापि किञ्चन वार्तिकमेव पठ्यते। यथासङ्ख्यन्नेष्यते, एतद् वार्तिकमेव अस्ति। नाम प्रथमं नाडी इति उपपदं, तस्मिन् उपपदे प्रथमात् धमाधातोः खश्, द्वितीयं मुष्टिः इति उपपदं, तस्मिन् उपपदे सति द्वितीयात् धेट् धातोः खश् इति न अर्थः इति यथासङ्ख्यम् अत्र अर्थः नास्ति, अपितु अत्र यथासङ्ख्यन्नेष्यते इति वार्तिकेन नाडीमुष्टयोः द्वयोः यत्किमपि उपपदं भवितुम् अर्हति, तथैव धमाधेटोः द्वयोः धातोः यः कोऽपि धातुः तत्र भवितुम् अर्हति। तत् यदा वयम् अधुना उदाहरणानि साधयामः तदापि एषः विषयः स्पष्टः भविष्यति। उदाहरणमस्ति नाडिन्धमः इति। नाडिन्धमति एवं विग्रहः भविष्यति। तर्हि नाडी ध्मा, नाडी अं ध्मा खश्, खशः अवशिष्यते। शित् एषः धमाधातुः बहुवादिकः, नाम यथा अस्माभिः नासिकन्धमः इति रूपं साधितं तद्वदेव सर्वापि प्रक्रिया, नूतनं कार्यं किमपि नास्ति। नासिकन्धमः इत्यस्य प्रयोगस्य इत्यस्य च बहुद्विरूपसिद्धिः गते पाठे मया विस्तरेण उक्ता आसीत्, सा दृष्टा स्यादेव। अतः नाडी अंधमा अ शपु, पुनश्च पाघ्राद्मः स्थाम्ना दाण दृश्यते धर्ति सतताम् इत्यादि दीर्घं सूत्रं यदस्ति तेन सूत्रेण धमास्थाने धमादेशः पररूपम् चित्यनव्ययस्य इत्यनेन नाडी इत्यत्र ईकारस्य ह्रस्वः इकारः भविष्यति। नाडी धम, धम खिदन्तं भवति शब्दस्वरूपम्, अतः अत्र किम् आसीत्, मुमागमविधायकं सूत्रम् अरुर्द्विषदजन्तस्य मम्, एतेन मुमागमः भवति, तस्य म अवशिष्यते। नाडी म धम, मकारस्य अनुस्वारः तस्य परसवर्णः, अनुस्वारस्य यै परसवर्णः इत्यनेन परसवर्णत्वेन नकारः एव लभ्यते। नाडीं नाडिन्धमः इति रूपं लब्धं भवति। नाडीं यः धमति, मा शब्दाग्निसंयोगयोः इत्युक्तं खलु इति। नाडी शब्दः नाम अस्माकं नलिका विशेषाः भवन्ति शरीरे, हिंदी में बोलते हैं नसें। हम्म? तादृश नाडीं धमति वैद्यः भवति सः, नाम इदानीम् अस्माकं यथा अत्र भुजा मध्ये सः यः नाडीं परिशीलयति, तत्र अङ्गुलिद्वयं त्रयं स्थापयति, तथा अस्माकं नाडी तत्र शब्दं करोति, अनुभूयते, तत् अस्माभिरपि श्रूयते, सः शब्दः अनुभूयते, वैद्येनापि अनुभूयते। धक् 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 धक्, हार्ट् बीट् यथा भवति तद्वत् नाडी मध्ये शब्दः भवति खलु। अतः तस्यां नाड्यां शब्दम् उत्पादयति यः, सः नाडीन्धमः भवति इति। एवम् अत्र अर्थः ज्ञातव्यः। नाडीन्धयः, अत्र पश्यन्तु, अत्र धेट धातुः अस्ति, खष् प्रत्ययः धातोः एकारस्य अयादेशः सर्वमपि नासिकन्धयः इति वदेव।
ह्रस्वः अपि पूर्वदेव खित्यनव्ययस्य इत्यनेन। तर्हि नाडीं पीबति नाम नाड्याः पानं करोति यः सः नाडीन्धयः। कथं पानं कथं सम्भवति इति चेत् व्याघ्रः भवति खलु अथवा सिंहः भवति, सः बहु चतुरः भवति। तस्य सविधे महिषतुल्यः महिषतुल्यम् अथवा गजतुल्यं बलं न भवति, परन्तु बुद्धिः भवति। सः आदौ भाययित्वा भाययित्वा महिषं धावयति अथवा गजं धावयति। यदा सः महिषः श्रान्तः भवति तदा आक्रमणं करोति। तदापि यदा महिषः दृढकायश्चेत् एकाकी आक्रमणं न करोति, बहवः आगत्य व्याघ्राः अथवा सिंहाः आगत्य आक्रमणं कुर्वन्ति। तदा सः बहु चतुरः भवति। सः पोस्ट्मार्टं कर्तुमपि तस्य बहु अनुभवः प्रकृत्या प्रदत्तः भवति। अतः सः अव्यवस्थितरूपेण महिषं न हन्ति। जैसे कैसे लग गए कहीं से भी स्टार्ट हो गए हैं तथा न भवति। सः प्रकृत्या प्रशिक्षितः अस्ति। सः किं करोति, सर्वादौ कण्ठे कण्ठे सर्वेषां पशूनामपि भवति अस्माकमपि एका नाडी भवति, तत्र रक्तस्य महान् प्रवाहः भवति। यदि मानवस्यापि सा नाडी कट् भवति चेत् रक्तं बहिः आगच्छति, मस्तिष्कं प्रति रक्तमेव न गच्छति, अधिकाधिकं 5 निमेषेषु मूर्छा आगच्छति, मरणं प्राप्नोति। तद्वत् सः अपि किं करोति, पश्यति महिषस्य सा नाडी कुत्र अस्ति यत्र यस्याम् अत्यन्तं रक्तस्य प्रवाहः भवति। तां नाडीं किञ्चिदिव कट् कृत्वा ततः रक्तपानं करोति, सम्यक् पिबति पिबति पिबति। यदा पश्यति एषः इदानीं मूर्छां प्राप्तवान्, डेड् अस्ति, अस्य रक्तं सर्वं मम उदरे जातं, तदा तस्य मन्दं मन्दं पोस्ट्मार्टं कृत्वा मांसं भुङ्क्ते। अतः तादृशाः ये नाडीं पिबन्ति, नाडी वस्तु नाड्याः पानं तु न शक्यते, परन्तु अत्र लक्षणम् अस्ति, नाडीद्वारा रक्तादिपानं करोति यः सः नाडीन्धयः भवति इति। सम्यक्। आम्। एवमेव मुष्टिं धमति इति, मुष्टिं धमः पूर्वदेवरूपसिद्धिः सर्वापि। सम्यक्। मुष्टिं धम नाम मुष्टिः भवति खलु, वयं यदा अस्माकं चतस्रः अङ्गुलीः अङ्गुष्ठं च एवं पिधाय स्थापयामः तदा मुष्टिकायाः निर्माणं जायते। तद् मुष्टिं धमति नाम को अर्थः, नाम मुष्ट्या शब्दं करोति इति तत्र भावः। मुष्टिं धमति इति यद्यपि कर्मपदमेव मुष्टिं, परन्तु क्वचित् मुष्टिं स्वीकृत्य भित्तौ ताडयति अथवा स्वशरीरे एव ताडयति मल्लं। हा? मल्लः शरीरे मुष्ट्या ताडनं कुर्वन् अपरं मल्लम् आह्वयति अथवा मुष्ट्या तस्य पृष्ठे ताडयति। तादृशः मल्लः मुष्टिं धमः भवति। मुष्टिं धयः मुष्टिं पिबति। तर्हि भवन्तः अत्र वदेयुः, अरे मुष्टिं पिबति नाम कथं सम्भवति, नाम मुष्टिपरिमितं यत्किमपि यः कोऽपि पेयपदार्थः अस्ति तस्य पानं करोति इति भावः। नाम मुष्टौ यावत् जलम् आगच्छेत् अथवा मुष्टौ मुष्टेः यावत् परिमाणम् अस्ति तावत् जलं तावत् फलरसः यः अस्ति तं पिबति यः सः मुष्टिन्धयः। एवं रीत्या प्रयोगस्य एतेषां प्रयोगाणाम् अर्थाः अत्र ज्ञेयाः। स्पष्टं मान्यः नाडीमुष्टयोश्चेति सूत्रस्य इमानि उदाहरणानि स्पष्टानि वा? एकः प्रश्नः अस्ति, आम् पृच्छामि वा? आं वदन्तु अवश्यम्। तत्र पूर्वस्मिन् सूत्रे नासिकास्तनयोः धमादयोः इत्यस्मिन् आम् स्तनन्दयः स्तनन्धमः इति नास्ति वा? धमः दयः एव अस्ति। हा एकक्षणं न, हा अस्तु, स्तनन्धयः इति अस्ति, हा हा हा। बालस्य ओके अस्तु। वस्तुतः कल्पयितुं शक्यते, परन्तु तादृशः प्रयोगाः न सन्ति इदानीं। प्रयोगः नास्ति, सत्यं स्तनन्धमः नाम इदानीं धमा धातुः अस्ति शब्दार्थकः शब्दार्थकः, अग्निसंयोगार्थकः। सत्यं सत्यं, समीचीनं। अतः स्तने शब्दं कथं, सः एकः विषयः। अतः स्तने अग्निसंयोगः कथम्, अतः एकः शब्दः। अतः तादृशीं कल्पनां कर्तुमेव एषः न गतवान्, कः ग्रन्थकारः। सत्यं, प्रायः समीचीनं। तादृशः प्रयोगाः विरलाः, अतः तादृशान् प्रयोगान् सः न कृतवान्।
यद्यपि कल्पयितुं शक्यते, कष्टं क्लेशः नास्ति, यदि तादृशी क्लेशः स्थितिः नास्ति। दृश्येत हम्म। कल्पयितुं शक्यते। कदाचित् शिशुः मातुः स्तन्यपानसमये बहुविधक्रीडां करोति मात्रा साकं, तथा यदि प्रसङ्गः अस्ति वक्तुं शक्यते, परन्तु तादृशः प्रयोगः विरलाः एव सन्ति महोदय। सत्यं। द्वितीयः प्रश्नः, तत्र सूत्रद्वयोः भेदः नास्ति किल, सूत्रद्वयस्य सूत्रद्वयस्य, क्षम्यतां, अथवा द्वयोः सूत्र सूत्रयोः। द्वयोः सूत्रयोः भेदः नास्ति किल, तत्र एकस्मिन् सूत्रे कर्तुं शक्नुमः किल, तत्र सूत्रद्वयं किमर्थं कृतम्? यतोहि तत्र यथासङ्ख्यम् इत्यस्य प्रवर्तना एव नास्ति किल द्वयोः सूत्रयोः मध्ये। हा, तर्हि सूत्रमेवं करणीयं कथम्? अत्र पश्यन्तु, नासिकास्तननाडिमुष्टिषु ध्माधेटोः इति खलु। आम् सत्यं महोदय। एकक्षणम् एकक्षणं, नाडीमुष्ट्योश्च 33, सोरि 31, उदिकूले रुजिवहोः खस्यात्। हाँ, यथा संख्यन्नेष्यते नाडी घटिखारी खरीषुपसङ्ख्यानम्। हाँ, भवत्याः पॉइंट अस्ति, सम्यक्। यत विशेषण नाडीमुष्ट्योः एव अनुवृत्तिः अग्रे अपेक्षिता इत्यपि नास्ति। यथा अग्रे तु अस्ति किम्, उदिकूले रुजिवहोः, अत्र तु रु उद इति अ, अ, तत्र उद उपसर्गपूर्वके कूल इति उपपदं साक्षादेव निर्दिष्टमस्ति। पुनः वहाब्रलिः इत्यत्रापि प्रसङ्गः। एकक्षणं व्याख्यानं पश्यामः। यथा सङ्ख्यन्नेष्यते, इदं तु भाष्ये स्पष्टं, घटिकारिखरीषूपसङ्ख्यानम् अतिकूले। अत्रापि नास्ति, तत्त्वोऽधिनिकारः किमपि कथयति। यत्तु यथासङ्ख्यमिति सूत्रे नाडीमुष्ट्योरित्युदाहृतं भाष्ये तत्प्राप्यमात्राभिवृत्य अभिप्रायणोक्तं, शब्दकौस्तुभे तु मतभेदेन बोध्यमिति स्थितम्। एतच्च इहैव सूत्रे भाष्यवृत्तौ च स्थितं, नाडीमुष्टो यथासङ्ख्यन्नेषवाग्रहाणां व्याख्यासु तु सा चर्चा न दृश्यते। यः विषयः भवत्या उत्थापितः, क्षणमेक अत्र पश्यामः। नासिका स्तनयोर्ध्वाधे काशिकाकारः किमपि वदति वा इति पश्यामः एकवारम्। पश्यतु, वहाब्रलिह इत्यत्र नाडीमुष्ट्योः प्रयोजनं नास्ति, मिथुनके नास्ति, तर्हि योगविभागः किमर्थः? हा, वस्तुतः नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च, हा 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 हा, अत्र एतद् वक्तव्यं महोदय। सूत्रकारेण यथासङ्ख्यनियमस्य अप्रवृत्तिः सूत्रद्वयं कृत्वा ज्ञापिता वर्तते। अस्मिन् सूत्रे अपि अस्ति किल, नासिकास्तनयोः किमस्ति? मादेटु काशिका यथासङ्ख्यम सङ्ख्यमत्र निश्यते इत्यपि तत्तु अस्ति। वार्तिकमेव अस्ति, अत्र हा यथा हा, तत्तु समानरीत्या अस्ति, सूत्रद्वयमपि कार्याणि तत्र समानरीत्या अस्ति। प्रतियोगसम्बन्धै। एकक्षणं, नाडीमुष्ट्योश्च, नाडीमुष्टि इत्येतयोः कर्मणोः द्वादशो खष् प्रत्ययो भवति। तेन सङ्ख्यादानुदेशो न भवति। अनुक्तसमुच्चयार्थश्चकारः। अच्छा अच्छा, एकक्षणम्, अत्र किञ्चिदस्ति प्रयोजनं, पश्यन्तु। अनुक्तसमुच्चयार्थश्चकारः। काशिकातः लब्धं समाधानं। न उक्तम् अनुक्तम्, तस्य अनुक्तस्य समुच्चयार्थः, नाम यः विषयः न उक्तः अस्ति तस्यापि अन्तर्भावार्थः चकारः कृतः अस्ति। तेन किं? तेन यानि उपपदानि न परिगणितानि तानि उपपदानि अपि स्वीकृतानि भवन्ति, यथा घटी, खारी, वात, वात इत्यादि तानि, यद्यपि वार्तिककारेण उच्यन्ते। अत्र पश्यतु, बोधयामि। अत्र पश्यतु, अत्र च ग्रहणसामर्थ्यात् एतद् यद् पठिष्यते खलु अग्रे वार्तिकम्, एतेषां समुच्चयः
विवक्षितः अस्ति सूत्रकारेण। यदि तु एकमेव सूत्रं कुर्यामः कथं, यथा अत्र पश्यतु, नासिकास्तन नाडीमुष्टिषु ध्माधेटोः। हम्म? तर्हि अनुक्तानां समुच्चयः न स्यात्। अनुक्ताः के सूत्र नाम सूत्रेषु अनुक्ताः के एते घटिखारी खरि, एते एतानि उपपदानि अनुक्तानि सन्ति। यद्यपि अत्र भवती एतदपि कथयेत् किम्, यत् अनुक्तसमुच्चयार्थः चकारग्रहणं कर, अनुक्तसमुच्चयार्थः चकारः ग्राह्यः इति खलु। तर्हि अत्रैव एकमेव सूत्रं कृत्वा नासिका, चकारः हा, तत्र नासिका स्तन किमस्ति तद्, नाडीमुष्टिषु च धमाधेटोः, एवमेव करोतु। अहं तदपि कर्तुं शक्नोमि परन्तु किल? तत्रापि वदामि, पश्यतु, नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च, एवं सूत्रद्वयकरणे नासिका स्तनयो नासिका स्तन नाडीमुष्टिषु ध्माधेटोः, एवं एकस्मिन्नेव सूत्र एकस्यैव सूत्रस्य करणे च लाघवं नास्ति, गौरवमपि नास्ति, समानता अस्ति। अतः लाघवगौरवदोषः एव नास्ति इति कारणतः पृथक्तया एव सूत्रं रचयामि। स्पष्टतापि भवति, स्पष्टप्रतिपत्तिरपि भवति, अपि च तत्र घट्यादीनामपि तत्र उपसंख्यानं जातं भवति इति विचिन्त्य एवं करणे सूत्रकारः स्वतन्त्रः। अन्ततः तत्र उच्यते स्वतन्त्रस्य मुनेः नियन्तुम् अशक्यत्वात् तदीयम् अनुशासनं यथा अस्ति तथा तत्र अस्माभिः मतिः करणीया। नाम ऋषिः स्वस्य शास्त्रस्य निर्माणे स्वतन्त्रः, वयं तस्य नियन्त्रणं कर्तुं न शक्नुमः इति वैयाकरणाः कथयन्ति। एतादृश सन्देहाः यदा जायन्ते तदा वैयाकरणाः एव तत्र कथयन्ति, स्वतन्त्रस्य मुनेः नियन्तुमशक्यत्वात् विद्यमान अनुशासनम् आदाय, नाम सूत्राणि आदाय तत्र अस्माभिः व्याख्यानं करणीयम् इति भावः। अस्तु महोदय, अवगतम्। समाहिता? आम् आम् महोदय। सम्यक्। हा, ततः इदानीमग्रे वार्तिकमस्ति, घटीखारी खरीषु उपसङ्ख्यानम् इति। तत्र घटी च खारी च खरी च, घटिखारी खरयः, घटिखारी खर्यः, ईकारान्तः अस्ति खलु विशेषणः। तेषु घटीखारी खरीषु, सप्तमी विभक्तेः बहुवचनान्तम्, उपपद सप्तमीरेव एषा, सप्तमी एव एषा। उपसंख्यानम् इति प्रथमान्त। वार्तिकस्य कः अर्थः? अर्थात् घटी इति शब्दः कर्म भूतः यदा उपपदं भवति, खारी इति शब्दः कर्म भूतः यदा उपपदं भवति, खरी इति च शब्दः कर्म भूतः उपपदं भवति, तदापि धमा धातोः धेट धातोः च तत्र खष् प्रत्ययः भवति इति वार्तिकस्य अर्थः। अतः घटीं धमति इति घटीं धमः, घटिं धमः, अन्या प्रक्रिया पूर्वदेव अस्ति। खित्यनव्ययस्य रुदिर्हृदन्तस्य मुं धमा धातो धमा स्थाने धमादेश, एतत् सर्वं पाघ्रात्मा इत्यादिकं सर्वं पूर्ववदेव अस्ति। घटिं धमः, सम्यक्। तर्हि घटी तु कालविशेषः भवति, तस्य धमनं कथम् इति लाक्षणिकः एव एषः अपि प्रयोगः। नाम घटिपरिमितः यः कालः अस्ति तावति काले धमति, शब्दं करोति अथवा अग्निसंयोगं करोति, एषः अर्थः घटिन्धमः इत्येतस्य। एवं घटिन्धयः इत्यपि लाक्षणिकः एव प्रयोगः। नाम एकघटिपरिमितः यः कालः
तावति काले पिबति पानं करोति अतः घटिन्धयः प्रक्रिया पूर्वदेव सम्यक् घटि इत्यत्र ईकारस्य ह्रस्वः खित्यनव्ययस्य इत्यनेन अवगन्तव्यम् अग्रे पश्यन्तु महोदय लाक्षणिकः इत्युक्ते किमस्ति? लाक्षणिकः नाम लक्षणं नाम यत्र मुख्यार्थस्य बाधः न भवति मुख्यार्थस्य बाधः भवति मुख्यार्थस्य बाधे अत्र सति हा अन्यार्थस्य बोधः भवति तत्र अत्र लाक्षणिकः किमस्ति? लाक्षणिकं न तदेव लाक्ष भवती लक्षणायाः लक्षणं यदि आदौ अवगच्छति तदा ज्ञायते लक्षणा यत्र भवति तत्र मुख्यार्थस्य बाधः भवति अस्तु। मुख्यार्थं विहाय अन्यार्थः तत्र स्वीक्रियते यथा गङ्गायां घोषः सत्यं। गङ्गायां घोष नाम गृहं गङ्गायाः प्रवाहे गृहं भवितुमर्हति वा नास्ति। न भवितुमर्हति तर्हि गङ्गायां घोषः इत्यत्र मुख्यः यः अर्थः अस्ति नाम गङ्गायाः प्रवाहे घोषः नाम गृहं तस्य तु बाधः भवति तर्हि कः अर्थः स्वीक्रियते गङ्गायाः तटे घोषः इत्यर्थः स्वीक्रियते एवं खलु सत्यम् अस्तु। तद्वदेव घट्याः धमनं न सम्भवति खलु यत् घटी तु कालवाचकः शब्दः तस्य कालः तु अमूर्तः भवति खलु तस्य तु मूर्तरूपं न भवति खलु अतः तस्य धमनम् अग्निसंयोगं च कथं कर्तुं शक्नुमः इति लाक्षणिकः प्रयोगः भवति मुख्यार्थः अत्र न स्वीक्रियते परन्तु घटी परिमिते काले सः धमनं करोति कस्यचित् वाद्यविशेषस्य वा शङ्खस्य वा अन्यविधस्य कस्यापि वा अतः स घटिन्धमः एवमेव घट्याः पानमपि न शक्यते अतः घटिपरिमिते काले सः पिबति इति च अत्र अर्थः ग्राह्यः स्पष्टं आं महोदय स्पष्टमस्ति। समीचीनं खारी परिमाण विशेषः जैसे हम बोलते हैं ना आजकल किलो ग्राम टन इत्यादि इत्यादि तद्वत् पुरा परिमाणाः एवं भवन्ति स्म यथा माषः आढकं खारी द्रोणः एतादृशाः शब्दाः पूर्वं भवन्ति स्म सम्यक् अतः अस्यापि उदाहरणमत्र ज्ञेयम् खारिन्धमः खारिन्धयः एवं तर्हि खारी एतावत् परिमाणविशेषः अस्ति यस्य तद्धमति शब्दाग्निसंयोगयोः इति खलु अतः अत्र तु साक्षात् खार्याः अपि दमनं शक्यते अतः खार्याः मूर्तरूपं भवति खारी एक पात्र विशेषः अस्ति जैसे हम प्लास्टिक की बकेट को लेकर के उस पर हाथ से डम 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 करें तो आवाज आने लगेगी ना तद्वत् खारी इति यः शब्दः अस्ति सः पात्रविशेषः परिमाणवाचकः वर्तते अतः तस्य धमनं तु साक्षादपि शक्यते अतः अत्र लक्षणायाः अपि आवश्यकता नास्ति खारिन्धयः खारि परिमितं दुग्धम् अथवा घृतम् अथवा जलं पिबति धयति यः सः खारिन्धमः अत्र खारिन्धय खारिन्धम इति उदाहरणं न दत्तमस्ति तद् अस्माभिः स्वमेधया अवगन्तव्यं तद् उदाहरणद्वयं स्व तत्र विवेकेन अवगन्तव्यं समीचीनम् आं महोदय। हा। खरी गर्धवी अर्थमेव कथयन् अस्ति खरी खरस्य पत्नी खरी नाम गर्दभस्य पत्नी खरी तर्हि खरिन्धमति किमपि सा भारम् उत्थाप्य न चलन्ती अस्ति अतः ताडनेन तस्याः शब्दम् उत्पादयति इति वा किमपि तादृशः जनः खरिन्धमः अग्निसंयोगयोः कदाचित् खरीं खर्य खर्यः पुच्छे अग्निं ज्वालयति कोऽपि तर्हि सः खरिन् कः न न खरिन्धमः हा तदेव अग्निसंयोगार्थः यदि धातुः स्वीकृतः तथा कोऽपि न करोति परन्तु कथञ्चित् विनोदः क्रियमाणः अस्ति
धयति खरिन्धयः। एतदुदाहरणम् अद्यत्वे प्रासङ्गिकम् अवगम्यते। वदामि वा? कदाचित् सोशल् मीडिया मध्ये दृष्टवान् अहं। स्वामी रामदेव महोदयः एकां खरीं स्वीकृत्य दोग्धि। सः पतञ्जलि योगपीठे किमपि अनुसन्धानं कृतवान्। उष्ट्र्याः दुग्धे के गुणाः भवन्ति, पुनः खर्याः अर्थात् गर्धभ्याः दुग्धे के गुणाः भवन्ति। तर्हि सः अजायाः क्षीरादपि अधिकान् गुणान् गर्धभ्याः क्षीरे प्राप्तवान्। सः लैब् मध्ये, तस्य सविधे पतञ्जलि योगपीठ हरिद्वारे 500 वैज्ञानिकाः कार्यं कुर्वन्तः सन्ति, ये नक्तन्दिवं शोधकार्यम् अनुसन्धानकार्यम् आयुर्वेदे कुर्वन्ति। 500 ततः अधिकाः एव सन्ति। तर्हि तत्र अनुसन्धाने क्वचित् आयुर्वेदे गर्दभ्याः क्षीरस्य गुणाः सङ्कीर्तिताः आसन्। सः तर्हि तद् आयुर्वेदवचनं स्वीकृत्य एक्स्पेरिमेण्ट् कृतवान्। सर्वं तत्र यन्त्रेषु संस्थाप्य के अत्र सन्ति, बेक्टीरियास्, जीवाणवः, विटामिन्स् इत्यादि इत्यादि सर्वं सः परिशीलितवान्। तर्हि सः तस्य तथा एक्स्पेरिमेण्ट् प्राप्तवान्। शतादधिकेषु रोगेषु, हार्ट् पेशेण्ट् अस्ति वा, शुगर् पेशेण्ट् अस्ति वा, बहुविधरीत्या घर्याः तस्याः क्षीरस्य तेन गुणाः प्राप्ताः। अतः आयुर्वेदस्य तादृशं पुरस्कृत नाम प्रयोगाः सन्ति कुत्रचित्, अत एव वार्तिककारेण लिखितं खलु। खरिन्धमः खरिन्धयः एतादृशाः प्रयोगाः सन्ति क्वचित् वैद्यके वा अन्यत्र वा, अत एव लिखितवान्। हाँ, यद्यपि खरिन्दयः तस्याः शावकः अपि भवितुम् अर्हति, तत्र चिन्ता नास्ति, तस्य शावकः अपि खरिन्दयः भवितुम् अर्हति। अतः एतादृशाः प्रयोगाः। अतः मया स्वामी रामदेव महोदय स्मृतः अधुना। केचन तस्य तत्र निन्दनमपि कृतवन्तः, क्या सन्यासी होके गधी का दूध पीता है। स स्वयं पानं कृत्वा दर्शितवान्, नाम दोहनं कृत्वा तदनन्तरं पानं कृत्वा दर्शितवान् सः तत्र सोशल् मीडिया मध्ये। तेन वैद्याः तु प्रशंसितवन्तः, परन्तु केचन न, धर्मशास्त्रे निषिद्धम् अस्ति गर्दभ्यः क्षीरं न पातमिति किमपि ते निन्दितवन्तः अपि। अस्तु, सः भिन्नः विषयः, विनोदार्थं कुतः। एवम् अत्र सन्ति विचाराः मान्याः। अद्य एतावदेव पर्याप्तम्। अहं प्रातः कक्षां न स्वीकर्तुं शक्तवान्। अग्रिमबुधवासरे तु प्रातः एव स्वीकरिष्यामि। वदन्तु, एतावता कोऽपि प्रश्नः अस्ति चेत् वदन्तु, अन्यथा उदिकूले रुजुवः इति सूत्रं वयम् अग्रिमे पाठे पठामः वा? आं महोदय। अस्तु तर्हि मङ्गलाचरणं कुर्मः। ॐ श्रौत्रार्हन्ति चणैर्मुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः सिद्धविद्यासम्प्रदायकृतुभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः ऊनचत्वारिंशः पाठः अथवा 29 पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।